तस्य तत्र पार्थक्यं प्रति व्यक्तिः प्रति बुद्धि संस्कार अंतःकरणे स्थितानां संसाराणाम् अनुरूपेणैव शब्दार्थयोः व्युत्पत्तिर्भवति वैखर्यां तु सर्वदा पार्थक्यम् एवं शब्दांश तत्र मुख्ये आगमिके सिद्धान्ते तु वर्णानां तत्तद्वर्णानां तत्तत् तत्त्वेन अन्वयः वर्तते तत्त्वं नाम भवति प्रकाशार्थं भवति अर्थः और विमर्शात्मकः भवति शब्दः शब्दांशस्य उत्पत्तिश्च अविहिता मूलाधाराद् यथा शिशोः किं भवति शिशोः तत्र मूलाधारे सुषुम्नादिद्वारेण प्रवेशपूर्वकम् अस्य अभिव्यक्तिर्भवति वर्णानां प्रकटकरणैः प्राणसंगात् प्रसूता विशिष्टवर्णानां किन्तु अर्थांश व्याप्तिः तत्त्वानां विश्वव्यापितया एव अविधानेन उक्तम् अत्र अर्थांशे साधकादि शरीरान्त अर्थांशोत्पत्तिः साधकादि आदि इत्यनेन अन्येपि ये जनाः ये आगमरहस्यं जानन्ति विश्वं किं भवति इति आगमोक्तरीत्या इति स्वतन्त्रा विश्वसिद्धि हेतुः अत्र विश्वं पदं षट्त्रिंशत् तत्त्वात्मकं विश्वं तो शब्द षट्त्रिंशत् तत्त्वात्मकं विश्वं भवति अर्थांशः और स्वरादि अकारादि क्षकारान्तानां मात्रिकाणां तत्र पृथिव्यादि शिवान्तानां तत्त्वानां भवति प्रकाशाध्वा इति नाम तद्भवति अर्थांशः अर्थांशोत्पत्तिः शरीरान्तार्थांश उत्पत्तिः भवति तदभिव्यङ्ग्य मातृकावर्णानां तत्र अर्थांशस्य अभिव्यङ्ग्यः मातृकावर्णान्ता शब्दांशोत्पत्तिश्च अविहिता किन्तु तत्र अर्थांशव्याप्तिः तत्त्वानां विश्वव्यापितया अविधानेन उक्ता एव तो ये अविधानेन वचनेनैव उक्तं यत् अंशव्याप्तिः और विश्वव्याप्तिः तत्र उभयोः एकस्यापि यदि विश्वव्यापित्वं तर्हि तस्यापि भङ्ग्या शब्दांशोत्पत्ति शब्दानामपि अर्थात् वर्णानामपि व्यापकत्वं विश्वव्यापित्वं अंजसैव सिद्ध्यते किन्तु तत्र अर्थांशव्याप्तितत्त्वानां विश्वव्यापितया अविधानेन उक्ता एव शब्दांशव्याप्तिरेव तु इदानीं वक्तव्यम् इति एवम् अविधानम् विश्वव्यापित्वं विश्वं हि नाम षट्त्रिंशत् तत्त्वात्मकः प्रपञ्चः इदानीं शब्दांश तत्र न्यासादिविधो शब्दांश व्याप्तिरेव इदानीं ऊह्यते तद्विभूतिकथनाय इति तेषां निष्पन्नानां वर्णानां विभूतिः अग्निशोमादिरूपेण व्याप्तिः ये ह्यधीतम् आसीत् अस्माभिः अग्निशोमरूपेण और अग्नीन सोमरूपेण अत्र द्वेधा अस्य विकल्पः वर्तते एकस्तु सोमरूपेणैव तृतीयः अग्नि इन सोमरूपादिरूपेण अर्थात् अग्निः सूर्यः सोम इत्यादिरूपेण इहापि विभूति अग्निशोमादिरूपेण अग्निशोमः आदिः येषां तेषां रूपेण निष्पत्तिः यदिह वर्णानां मीलनादिकथनं तदपि व्याप्त्यन्तराविष्करणार्थमेव वर्णानाम् ईरणं को उक्तम् चतुष्केषु नाख्ये अच्छा ये नपुंसकानां स्वरेषु ह्रस्वानां पुमात्मकत्वं ह्रस्वानां दीर्घाणां स्त्रियात्मकत्वं और रीलि लिलि इति अनयोः चतुर्णां षण्डात्मकत्वं
अपि भवति इति यः अस्माभिः तत्र आगमिकत्वात् प्रकरणस्य कथं भवति इति अत्र न भवति शङ्का। येभ्यः 38 कलानाम् उत्पत्तिः। 38 कलाः सन्ति। 10 कला ब्रह्मणः, 10 कलाः विष्णोः, 10 कला रुद्रस्य, आहत्य कति भवन्ति? आहत्य भवन्ति 30 कलाः। और चत्वारि कलाः, चतुः कलाः ईश्वरस्य, चतुस्त्रिंशत्। न ये अष्टाविंशति कला यत्र न लिखितं व्यापकश्च द्विवर्गाः स्युः तत्र पञ्चविभेदकः। यत्र 38 कलामता शशीनाग्न्युत्थिता यस्मात् स्वरपृथग्व्यापकाक्षराः तत्त्रिभेदसमुद्भूता 38 कलामता। अर्थात 16 स्वराः, सोमाः, कभादिठान्ताः। अच्छा हाँ, ये 12 कलाः, कम्बं घम्बं खम्बं गम्बं घम्पम् इति एतेषाम् एकवारं का खा ग घ न च छ ज ज झ य ट ठ ठकारपर्यन्तं तदनन्तरं विपरीतं युज्यते। डम ढम णम तम थम दम हम तम नम पम हम पम और भम। एवं भवति कम्बम कभादि ठडान्त भवन्ति 12 स्पर्शयुग्माः और 10 यरलवाः अलक्षाः 10 व्यापकवर्णाः। एवं भवति 38 संख्या। इक्को निर्गतः। अग्रे पठ्यताम् बॉबी भट्टजी। सप्तश्लोकस्य प्रयोगकरन् देवविवरणं स्वामीचरण। हाँ जी। स्वराणां सौम्यत्वे हेतुं वदन्निति तिथि कलाव्याप्त्युपादिन विषयम् एव शोभेनाग्निविभागत इत्यत्र तु देवो तदात्मविनिवेशित दिव्यभावेत्य अयमेव हेतुः स्यात्। चिदग्ने प्रकृति सोमतन्मेलना सूर्यात्पन्नतयैव तथात्वाद् इति बिन्दुविसर्गयोस्तत्त्वम् इति बिन्दोः आदान स्वभावतया चित्सूर्यत्वं विसर्गस्य विसर्जन स्वभावतया शक्तिमात्रताकारत्वं सूर्येन्दो रसादान विसर्जनस्वभावत्वाद् इति भावाकार निर्वर्तक कत्वेन इत्यनद्वयगतदिनमासकरत्वमुक्तम्। इतर स्वरदित्य यन द्वयगतदिनात्मकत्वम् उक्तं। पंचानामेव दिनानां अनिलाप प्राणाग्निलाम्बूखातया और अनिलापो अनिलाम्बू खात्मकतया अत्र स्वामीचरण स्पष्टं नावर्तते। ख आकाशः इपो वर्तते। प्राणाग्नि अनिलादो कः श्लोकः। जी सप्तम श्लोकस्य व्याख्या स्वामीचरण। सप्तमश्लोकस्य व्याख्या। जी। तृतीयपटलस्य सप्तमश्लोकः। जी स्वामीचरण। स्वराणां सौम्यत्वे तत्र हेतुं वदन्निति। ये अत्र मूलं वर्तते स्वरैः सौम्या स्पर्शयुग्मैः सौरायाद्याश्च वह्निजाः 16-12 संख्या स्युः क्रमशः कलाः। 38 संख्या कथं साध्यते? 16 स्वराः और व्यंजनानां युग्मकं सौरकलानां युग्मकम् अर्थात 24। तदनन्तरं 10 कलाः भवन्ति स्पर्शस्य। 12 कला स्पर्शाणां नहीं 24 और 10
व्यापकवर्णानाम् एवम् आहत्य 38 कलाः सन्ति। तो येषां स्वराणां सौम्यत्वे हेतुः स्वराः सौम्याः स्वराः सौम्यत्वे चन्द्रसम्बन्धाः स्वराणां कथं भवति इति कलाव्याप्ति उपपादनविषयम् एव। तिथीनां कला तत्र प्रतिपद आरभ्य पूर्णिमापर्यन्तं पूर्णिमाम् आरभ्य प्रतिपत्पर्यन्तं तिथीनां यः क्रमः कलानां व्याप्ति उपपादनविषयम् एव। अतैव स्वराणां सौम्यत्वं ललितासहस्रनामे में आगच्छति मुख्य विकसत् तिथ्यमण्डला सोमेन अग्निविभागत इत्यत्र तु देवी तदात्मविनिवेशित दिव्यभाव इति अयमेव हेतुः स्यात्। चिदग्निप्रकृति सोम तन्मेलन सूर्यात् सूर्योत्पन्नतया एव। सूर्यः कथम् उत्पन्नः चिदग्नि प्रकृति सोम येषां मेलनेन सूर्योत्पन्नतया एव। तथात्वात् बिन्दुविसर्गयोः तत्त्वम् बिन्दोरादान स्वभावतः था बिन्दोः आदान स्वभावत्वात् अंतर्मुखत्वम्। बिन्दुर्भवति तन्नादः श्रूयते तदानीम् अंतर्मुखः भवति। विसर्गः सृष्टिः यदानीं सृष्टिक्रमः अनुसर्यते तदानीं विसर्गो हि नाम बहिर्मुखता और आनंद तत्र बिन्दुः नाम नादात्मकः बिन्दुः भवति। आदान स्वभावत्वात् विसर्गस्य विसर्जन स्वभावतया शक्त्यां मृताकारत्वं शक्त्यमृताकारत्वं सूर्येन्दोः रसादान विसर्ग स्वभावत्वात् इति भावः। सूर्यस्य सौम्यात्मकत्वम् अधिगतं न वा? वरै सौम्या स्पर्शयुग्मैः सौराः याश्च वन्यजाः 16-12 संख्या स्युः क्रमशः कलाः 38 कलाः कीदृश्यः भवन्ति। तो एतान् आहत्य अत्र 38 कलापक्षे एकं मतं। द्वितीयं 50 कलानाम् उद्भवः। वर्णेभ्यः एव तारस्य पंचभेदैस्तु भूतवेः सर्वगाश्च समतुपन्ना 50 संख्यका कला यस्य विच्छेदः यज्ञो आसीत् पंचानामेव दिनानां प्राण इतरस्वरवत् इति अयनद्वयगत दिनात्मकत्वम् उक्तम्। कालनिवर्तकत्वेन इति अयनद्वयगत करत्वम् उक्तम्। अच्छा, ये देवानां पितॄणां देवानां भवति एक अयनं। देवानां दिवसः किं भवति? देवतानाम् अयनं। तत्र किं भवति? षण्मासाः भवन्ति रात्रिः षण्मासानां दिवः भवति दिनं भवति। एवं द्वितीयमासकरः दिन एकः कालनिवर्तकत्वेन इति अयनम् एकम् अयनं भवति षण्मासपर्यन्तं दिनं षण्मासपर्यन्तं रात्रि। तो अयनद्वयगत दिनमासकरत्वम् उक्तम्। तत्र दिनस्यापि दिवारात्रि विभागः मासेऽपि शुक्लपक्ष और कृष्णपक्ष इति भवति। एवं भवति कालस्य निर्वर्तकत्वं सूर्यस्य चन्द्रमसश्च रसादान विसर्जन स्वभावत्वात् इति भावः। तो अत्र सूर्यः यदि इन बिन्दुः विसर्गः सूर्यः अनुस्वारः और कौलमते विपरीतं भवति सूर्यः विसर्गः बिन्दुः अनुस्वारः। तो तत्र विसर्जन स्वभावः विसर्गः भवति विसर्जन स्वभावः वर्षत्येष तपत्येष
एवं विसर्जन विसर्जन स्वभावः भवति सूर्यस्य कालनिवर्तकत्वेन अयन द्वयगत दिनमासकर करत्वम् उक्तम्। अयनद्वये दिनानां संख्या षण्मासानि भवन्ति। षण्मासाः और दिनानि कति सन्ति? एकशताधिक पञ्च एकस्मिन् अयने कति दिनानि भवन्ति बॉबीजी? अशीत्युत्तरम् एकशतम्। एकशतम्, अशीत्युत्तर एकशतदिनानि भवन्ति। इतरस्वरवत्, मते हाँ जी, हाँ, स्वरमते एव। इतरस्वरवत् इतरस्वरवद् इति अयनद्वयगतदिनात्मकत्वम् उक्तम्। इतरस्वरवत् तत्र इतर अष्टादश पञ्चानामेव दिनानां पञ्चानामेव दिनानां प्राण अग्नि अम्बो अग्नि अग्नि प्राणाग्नि अनिलाम्बु खात्मकतया अम्बोः आकाश, ये खकारः आकाशः, अम्बोः पृथिवी, इला, अत्र अग्नीला एवं भविष्यति अस्य पदच्छेदः। प्राणः, अग्निः, पृथिवी, अम्बो जलम् और आकाशः। तत्र प्राणः भवति वायोः उपलक्षणम्। प्राणः वायुः, अत्र इला भवति पृथिवी, अम्बुः जलम् और प्राणः वायुः, अग्निः अग्निरेव और खात्मकः खकारः खकारः किं भवति? आकाशः। तो पञ्चानामेव दिनानां पञ्चभूतात्मकतया तत्स्वभावानां पर्यायतः प्रवृत्तिः अयनद्वयेऽपि लक्ष्यता। पञ्चानामेव दिनानां तेभ्य एव तु तावत्याः शक्तिभिर्विष्णुमूर्तयः तावत्यो मातर्भिः सार्धं तेभ्यः स्युः रुद्रमूर्तयः। वर्णेभ्य एव तारस्य पञ्चभेदैस्तु भूतगैः सर्वगाश्च समुत्पन्नाः पञ्चसङ्ख्या पञ्चाशत् संख्यकाकरा। इदानीम् आदौ द्विरूपं, तत्र द्विः भवति सूर्य और चन्द्रात्मकं, तृतीयं सूर्य चन्द्र अग्न्यात्मकं, पञ्चात्मकं, षट्त्रिंशत् तत्त्वात्मकम्, अष्टात्रिंशात्मकं कलानाम् त्रिंशदात्मिका कलाः। तदनन्तरं भवति इदानीं पञ्चाशत् आत्मिका, पञ्चाशत् कलात्मिका, पञ्चाशत् कलानाम् उद्भवः कुतस्मात् भवति? वर्णेभ्य एव। अत्र पञ्च इति पञ्चानामेव दिनानां पञ्चत्वं कुतस्मात् प्राप्यते? प्रणवस्य पञ्चकला इत्यस्मात्। पर्यायतः प्रवृत्तिरयनद्वयेऽपि लक्ष्यत इति सूक्ष्ममर्थं दर्शयति। अनेन इति कालरूपतिथ्यात्मकत्वम् इति व्याप्त्यनन्तरम्। कालरूपतिथ्यात्मकत्वं ये अस्मिन् विवरणम् एव नास्ति। अस्य सम्पूर्णस्य केवलं पदयोजनमात्रं वर्तते, विवरणं केवलम् अस्य वर्तते। 35तमस्य भुक्तिर्बिन्दुकलासु युज्या। स्पष्टं भवति न वा बॉबीजी? एवं पठ्यते। अर्थक्रमः बलीयान् भवति इति न्यायेन इळा पृथिवी, अम्बु जलम्, अग्निरेव, प्राणाः वायुपर्याय और खा आकाश। पञ्चानामेव दिनानां पञ्चभूतात्मकतया तत्स्वभावानां पर्यायतः प्रवृत्तिः अयनद्वयेऽपि लक्ष्यत इति सूक्ष्मम् अर्थं दर्शयति। अनेन इति कालरूपतिथ्यात्मकत्वम् इति व्याप्त्यन्तरं। कालो अत्र मासा अवयवलक्षणः, अत्र बिन्दो उभयात्मकत्वम् अस्ति। सोमस्य तिथिर्निवर्तकत्वे तदङ्गतया सूर्यस्य तत्रोपस्थित
त्वादित्यवचोद्वयं वचोदित्य अवबोधव्यं कार्यानुसारणेति शान्ति कर्मसु बिन्दुयोगः समृद्धि कर्मसु विसर्गयोगः मिश्रप्रयोग उभयोग इति भावः तयोर्विकार विस्तार इति केवलयोर्बिन्दु विसर्गयोर्विभूति विस्तारः। अस्य किं प्रयोजनं? कर्मसु यत्र शान्ति पुष्टिकरं क्रियते तत्र बिन्दुयोगः, सूर्यस् न चन्द्रमसः योगः, समृद्धिकर्मसु सूर्ययोगः विसर्गयोगः, मिश्रप्रयोगे उभययोगः इत्येव अस्य कस्मिन् कर्मणि कस्य योगः भवति इत्येव अस्य प्रयोजनं। तयोर्विकारविस्तार इति केवलयोर्बिन्दुविसर्गयोः भूतिः विस्तारः। तयोर्विकारविस्तारः, तयोः बिन्दोः विसर्गस्य च विस्तारः। अत्र स्पर्शानां सौरत्वम् इति मासकालादिव्याप्त्युपपादनविषयम्। स्पर्शाः कादिमान्त्या और कादिमान्ताः अस्मिन् पक्षे खकारादि ठकारान्ता और डकारादि भकारान्त, डकारादि भकारान्त, ये एक कंभम गंपम घंपम एवं ये द्वादशकलाः सूर्यस्य यत् उक्तं तस्याप्यत्र प्रसंगः शक्यते, समन्वयः शक्यते। स्पर्शानां सौरत्वम् इति मासकालादि व्याप्तिमुपादनविषयः। विषयं व्याप्तिं च वदन्, व्याप्तिं च वदन्निति। वदन्निति। अग्रे पठ्यते। तदन्त्य आत्मेत्यतः प्रभृति तत्रूपेण व्याप्ति कथनं तथा प्राक्स्पर्शानां तद औचित्य कथनमिति विभागः तेषां भूतेन्द्रियमात्रादिसम्बन्धयोग्यता योग्यतार्थम् इति मात्रास्तन्मात्रा मनो अहंकार बुद्ध्य अव्यक्तात्मवर्गस्यादिशब्देन ग्रहणं वाच्यवाचकलक्षणो अत्र सम्बन्धः यद्वा कवर्गस्य भूतै इत्यादि लक्षणः तत्सम्बन्ध कथनमेव चार्थाद् अव्याप्ति कथनं भवति पांचविध्यम् इति कखादीनां पुंस्त्र्यादि साधारणकारतया तादृशे पृथिव्यम् अम्बवादी मान्य संबंधे मति तद्वर्गविशेषं संबंधस्य तदुचित विद्याधीनत्वाद् इति भावः। तदन्त्य आत्मा रविः स्मृत इति मकारस्य जीव सूर्यात्मकत्वम् उक्तं चिदादित्य एवाध्यात्मं जीवात्माधिदैवतं च सूर्य इति तदुक्तं जीवादित्यन्तमहम् अतनुमिति तदा हान्त्यो मकार इति परे क्रमात् इत्यत्र विवक्षितं कर्मं दर्शयन्नाह भादय इति चतुर्विंशति तत्त्वयोग इति योगस्तद्वाच्यतया सम्बन्धः यद्वा मंत्रदशायां संयोगः तेन स्पर्शाक्षराः सौरा इत्येतद्विवृणोति स्पर्शानाम् इत्यादिना मासात्मिका व्याप्ति अपीहाभिप्रेता यद्वक्षति शस्यादि कलारूपतिथि माम अभ्राजकादि संबंधेन इति अत्र तपन तापनादयो मासमूर्तयः तेन कभादि द्विद्विवर्णा वक्ष्या वक्षति च कभाद्या वसुधा सौरा इति तेषां पक्षद्वय लक्षणत्वात् तद उत्पत्तिरिति प्राणाग्नि अनिलाम्बु खा वसुधा वसुधा धर्मात् अर्थात्मकम्। यथा सूर्यस्य अग्नेः भवति किं धर्मात्मकत्वं, दशकला धर्मात्मक तदैव सूर्यस्य अर्थप्रदद्वादशकलात्मकः। तो द्वादशकलानां भवति कंभम गंफम गम्मम इत्यादि। वसुधा सौरा, वसुधा अर्थप्रदा, तेषां पंचद्वय पक्षद्वय लक्षणत्वात् उपपत्तिरिति। उभयोऽपि पक्षयो अस्य लक्षणत्वं पक्षद्वयेपि साधु तत्र मन्यते। प्राणाग्निल
अम्बुखात्मका इत्येतत् पञ्चविभेदतः ये पञ्च स्पष्टं भवति खात्मकम् इला इति प्रथमं द्वितीयम् अम्बु तृतीयम् अग्निः चतुर्थः प्राणः अर्थात् वायुः खा आकाशः पञ्चमः पञ्चविभेदतः इत्येतद् विभागाभिप्रायं किमनेन उक्तम् इत्यत्र आह ये यदि पक्षद्वय लक्षणत्व अत्र प्राणाग्नि पंचभूतात्मकत्वं पंचविभेदतः यत् प्रोक्तं तस्य किं प्रयोजनं न चतुर्विंशति तत्व संबंध क्रम इति तो तत्र चतुर्विंशति तत्वानां संबंधः अत्र संबंधक्रम अत्र न उक्त इति शेषः चतुर्विंशति तत्वानां संबंधक्रमः यथा पृथिवी वायु तेज आकाशानां भवति शब्द स्पर्श रूप रसगन्धाः गुणाः येषां वचनादान गमन विसर्ग आनंद इत्यादि नाम पृथिव्यादिभ्यः अन्वयः श्रोत्रचक्षुरसना घ्राण जिह्वा इत्यादि नाम शब्दस्पर्श रूप रसगंधेन संबंधः एवं अंतःकरण चतुष्टयस्य हृदयस्य वा येषामपि पंचमहाभूतेभ्यः संबंध तो चतुर्विंशति तत्व संबंध क्रमः अत्र न विद्यते उक्त इति शेषः तथा ही सति नणादीनां स्पर्शत्वादिभिः संबंध आपद्यत इति भावः तो तत्र ये स्पर्शत्वं नकार नकार इत्यादीनां स्पर्शत्वं भवति ङञण नाम येषामपि स्पर्शेऽन्तर्भावः भवति शब्दशास्त्ररीत्या व्यायाति पंचमा तत्वे हाँ जी णनादि स्पर्शत्वादिभिः संबंध आपद्यत इति भावः भूतैः सहोदयक्रमः कचटत कचटतप इत्यादि क्रमेण संबंधो अत्र विवक्षितः तत्प्रधान मंत्र ग्रह नक्षत्रादि उदयो भी अत्रापि समान स्पर्शाणाम् अत्रापि समान स्पर्शाणां समानः प्रधान मंत्र ग्रह नक्षत्रादि उदयः अत्र मंत्र अत्र गणेशानामपि ग्रहणं भवेत् मंत्र ग्रह नक्षत्र योगिनी राशिषु अपि द्वादश राशिषु अपि एवमेव क्रमः वर्तते स्पर्शानां व्याप्त्यन्तरम् एतद् अर्थात् भवति पंचशो वर्गद्वयम् इति तदुच्य स्थूल सूक्ष्म भूतानि अन्वयार्थम् एतत् तेन तादृग्व्याप्तिः लभ्यते प्राणाग्न्यादिक्रम इति प्राणाग्नि इलाम्बुखात्मका इत्ययं क्रम इत्यर्थः प्रागवद् व्याप्त्यन्तरम् एतत् तत्प्रधानमन्त्राद्युदय इहापि समान एव ननु भ्राजकादि दशाग्निरूपेण व्याप्तिरेतद् उत्पादनार्थतया हेतुरपीह दर्शितव्यः यत् ये अयं क्रम इत्यर्थः प्राणाग्न्यादिक्रमः अत्र प्राणाग्नि इलाम्बुखात्मकः इति अयं क्रमः अत्र प्राप्तं प्राग्वत् व्याप्त्यन्तरम् एतत् तत्प्रधानमन्त्राद्युदय इहापि समानैव ननु भ्राजकादिदशाग्निरूपेण व्याप्तिरेतद् उपपादनार्थतया हेतुरपि दर्शितव्या तो ये अत्र शंका क्रियते भ्राजकादिदशाग्निरूपेण व्याप्ति एतद् उपपादनार्थतया तत्र भ्राजकादिदशा अग्निभ्राजकः भवति रजस्कपाके तु रजस्कपाके तत्र भ्राजकादिदशा अग्निरूपेण व्याप्ति एतद् उपपादनार्थ एतद् व्याप्ति उत्पादनार्थतया अत्र हेतुः दर्शितव्यः तत्राह व्यापकानाम् इति
ओम तत्सदोम हरे। कालाग्निरेव नृसिंह नृसिंह रूप। अग्नेः नृसिंहत्व श्रीमद्भागवते नृसिंह एव वर्तते। अग्नितत्त्वम् एव मन्यते नृसिंह। ये किं वर्तते नृसिंहस्य एकः कश्चित् मालामन्त्रं वर्तते श्रीमद्भागवते। तत्र नृसिंह एव कालाग्निरुद्रः। कालाग्निरेव नृसिंहरूपः। अत्र क्षकारस्य अग्न्यात्मकत्वं तदंशात्मकत्वं च इष्यते। क्षकारस्य अग्न्यात्मकत्वं तदंशात्मकत्वं चेष्यते। तस्य कालाग्निरूपतया पूर्वेषां समष्टिरूपत्वेन तेषु अनुगमो अत्र प्रतिपिपादयिष्यत् इति ज्ञेयम्। तो अत्र आदौ प्राण अग्नि इलाम इल अम्बो खात्मकः। तत्र व्यापकानाम् अपि इति। पठ्यताम्। पञ्चाशद्वर्णेभ्यः कथमिति तत् त्रिभेदसमुद्भूता इति एतावद्वर्णेभ्यो अष्टत्रिंशत् कलोत्पत्तिरुद्देश्य तदा खेयम् आशङ्का स्यादिति भावः। वर्णानां पञ्चाशत्सङ्ख्यत्वेऽपि प्रकारभेदेन अष्टत्रिंशत्सङ्ख्यत्वादिति परिहारः। स च प्रकारः शस्यादिकलारूपेत्यादिनोक्तः। शशीनाग्निकलारूपास्तावत्ति तिथिमासाग्नेयः मासानां मूर्तित्वेन भावप्रधानतया मधु माधवादित्वेन तपनतापनादित्वेन च व्यवहारः। शक्तिभावप्रधानतया च तपनी तापन्यादिव्यवहारः। एवं तिथो नामग्निनामप्य अवगन्तव्यं। तत्र भ्राजकादयो अग्नेर्मूर्तयो धूम्राचिरादयः शक्तया अमृतो मानद इत्यादयः। शशिनो मूर्तयो अमृतादि मानदेत्याद इत्यादयः प्रतिपदाद्यश्च शक्तय इति तत्सम्बन्धस्तद्वाचकभावः। मूले स्वरस्पर्शव्यापकाक्षराति व्यापक अक्षरा इति स्पर्शव्यापकवर्णानां ग्रहणं मण्डलत्रये मन्त्रैर्व्यापकम् इति। शशीनाम् अग्न्युत्थिता यदि मण्डलानां खकलापेक्षया समष्टिता अभिधानदेवमुक्तं। कलानां वर्णसंयोगं च इति तत्त्रिभेदसमुद्भूता इति वर्णभ्यस्तद उत्पत्त्यभिधानात्। मूले स्पर्शयुगमैरिति कभादिग्रहणम्। वक्षति च कभाद्या वसुधा सौरा इति सोमादिकलारूपेण वर्णानां आदि इति स्पष्टं जातम्। ककारादिता बादिग्रहणम्। नहीं क क कम ख क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ। ण त थ द ध न। नहीं प ह ब तदनन्तरं विपरीत ठ ठकारेण कम कम भम गम फम घम ngम यम जम। एवं एकः वर्तते ककारादि ठकारान्त पर्यन्तं। तदनन्तरं डकारादि और भकार पर्यन्तं विपरीतेन प्रयुज्यते। एवं कम भम गम पम घम पम ngम पम एवं युग्मं भवति। तो स्पर्श युग्मैः अर्थात कभाधिग्रहणम्। मूले स्पर्श युग्मे कभाधिग्रहणम्।
कभादिग्रहणं वक्षति च कभाद्या वसुधाः सौरा इति। कभाग्रे येषाम् एकैकस्य कलायाः एकैकायाः कलायाः अभिधानं वर्तते। अकारो द्वौ अकार उकार मकार इत्यस्मात् येषाम् उत्पत्तिः कथं भवति कलानां तदग्रे वक्ष्यते। सोमादिकलारूपेण वर्णानां व्याप्ति इयम् उक्ता। कवाध्याः वसुधाः सौराः सौराकला सोमादि अमृता मानिदा तुष्टि इत्यादि सौम्यकलाः और अग्निकलाः किमासीत् अग्नीनां शं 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 पुष्माणाः तपिनी तापिनी इत्यादि तपिनी तापिनी धूम्रा मरीचि ये शम शम सम 10 वर्णानां अग्नयः भवन्ति एभ्यः यादियर्णा यरलव शशसः क्ष तो ये किं भवन्ति अन्तस्थानाम् और ऊष्मान् अन्तस्था ऊष्माणश्च आहत्य भवन्ति वह्निकला और कादि ढान्ता कादि कभादि युग 12 युग्माः भवन्ति सौरकला और अकारादि अकारान्ता 16 कला भवन्ति चन्द्रमसा कला। तो एवं सौमादिकलारूपेण वर्णानां व्याप्तिः। चंद्रमा यत्किमपि चंद्रमसा सूर्येण अग्निना यद्व्याप्यते तद् एतेषां वर्णादिरूपेण अपि तत्सर्वं व्याप्नोति। अत ब्रह्मादिरूपेण तेषां व्याप्तिः उच्यते। अग्रे पठ्यते वर्णेभ्यः वर्णेभ्यः एवेति 50 संख्यका कला समुत्पन्ना इत्यन्वयः। तारस्य भूतगैः पञ्चभेदैस्त्विति भिन्नेभ्यः इति शेषः वर्णानां विशेषणं च एतद् प्रणवस्याकारादि नादान्तैः पञ्चभिरंशैः वर्णानां समुदितानां पञ्चवर्गतया भेदः। ते च प्रणवांशा पृथिव्यादि प्रणवस्य अरादिनादान्ते अकार उकार मकार बिंदु नाद एभ्यः पंचभिः अंशैः वर्णानां समुदितानां पञ्चवर्गतया भेदः। तत्र कथं भवति आकारेण तत्र अग्रे वक्ष्यते। आकारेण भवति ब्रह्मणः दशकला उकारेण विष्णोः दशकला मकारेण रुद्रस्य दशकला और बिंदु इत्यनेन ईश्वरस्य चत्वारि कलाः और षोडश कला नादात्मका। प्रणवस्याकारादिनादान्तैः पञ्चभिः अंशैः वर्णानां समुदितानां पञ्चवर्गतया भेदः। स्पष्टम्? जी स्वामी चरण। तेज प्रणवांशाः पृथिव्यादि पंचभूतात्मका इति भावः। तो अकार उकार मकार अर्ध बिंदुनाद एतेषाम् एषु पृथिव्यादिभ्यः अपि समन्वय पंचभूतेभ्यः अपि समन्वयः भवति। अत्र प्रणवांशानां भूतानां च वर्णकलाभिः समष्टितया सम्बन्धः इत्यवबोद्धव्यम्। समष्टितया अपि सम्बन्धः व्यष्टितया तत्र किं भवति ये व्यष्टितया शरीरादिषु तत्र शरीरस्य अनुष्ठातुः शरीरान्तः अपि शरीरान्तेऽपि भवति और व्यष्टितया अपि व्यष्टिं समष्टिं च व्याप्नुवन्ति। सर्गास्तु स्वर्गास्त्विति पंचभूतानां सकल पंच सर्वगास्तु अस्य येषां व्याप्तिः सर्वगत्वं येषां कथं सकल पंचविधार्थानुगमात् संपूर्णं पाङ्क्तेन वा इदं सर्वं व्याप्तं। श्रुति किं कथयति पाङ्क्तं वा इदं सर्वं पंचशः पाङ्क्तेन पंचसंख्यात्मकेन पंचमहाभूतेभ्यः सर्वं व्याप्तम्। तो यदि येषां अकारादि प्रणवांशैः और यद्वा ब्रह्म विष्णु रुद्र ईश्वर सदाशिवानां कलाभिः कलाभिरपि भंग्या सर्वं
व्याप्यते अतएव एतेषां सर्वगाः सर्वात्मकत्वं सर्वव्यापकत्वम्। पंचाशद कलान्यासः पंच प्रणवांश योगो अकारादि योगा सचार्थात् कलानां समुदायतः स्यात्। भूतयोगः पृथिव्यादियोगः च समुदायतः तत्र समुदायतः कलानां समुदायतः समुदायः पृथिव्यादीनां पृथक् पृथक् पृथिव्यादीनां कलानां येषां समुदाय आहत्य भूतयोगः भवति। एतत् किम् अनेन किं सिद्ध्यति? सर्वगात्वं सर्वगाः सर्वापि कलाः सर्वगाः सर्वव्यापिन्यः। तत् कथं भवति कथं सिद्ध्यति? यतोहि सर्वं पञ्चभूतात्मकं सर्वं पञ्चभूतात्मकं तत्र पृथिव्यादीनाम् एकैकस्य कलाभिः सम्पूर्णं विश्वं व्याप्यते। यद्वा विश्वमेव पञ्चभूतात्मकं पञ्चभूतानां च कलात्मकत्वं रोवनं शशि समुदायत एव। तत्सम्बन्धि वर्णाः तत्सम्बन्धी वर्णयोगः कटपटाकारादियोगः स तु प्रत्येकमेव सम्भवति। तत्सम्बन्धी सर्वयोगं च इति पञ्चप्रणवांशभूतसम्बन्धीनां तन्मात्रोभेन्द्रियभूत इन्द्रियभूतकलाबीजानां सर्वेषां योगं च इत्यर्थः। सर्वगा इत्यस्यार्थो अयमुक्तः। अयम् उक्तः। दीक्षापटले तु मन्त्रकृतिं वक्ष्यते। अग्रे दीक्षापटले मन्त्रकृतिं मन्त्राणाम् अत्र व्यापकत्वं कथं भवति? मन्त्रेषु ये वर्णाक्षराणि यद्वा तेषां कलानां व्यापकत्वं व्याप्तिः कथं भवति इति अग्रे वक्ष्यति। लं पृथिव्यात्मने ये पूजादौ करते लम पृथिव्यात्मने गंधाय नमः, हम आकाशात्मने पुष्पाय नमः, यम वायव्यात्मने धूपाय नमः, रम तैसात्मने दीपाय नमः, ओम अमृतात्मने नैवेद्याय नमः। वर्ण प्रणवांशभूत तत्संबंधी वर्ण योगम इति वा विवरण पाठः। पाठभेदे वर्ण प्रणवांशभूत तत्संबंधी वर्ण योगम तद्भवति विवरणकारस्य विवरणे पाठान्तरः। अत्र दीक्षापटले मंत्राणां कृप्तिः लम पृथिव्यात्मने इत्यादि पंचव, किन्तु अत्र एकः बाधः समायात्। मंत्रकृप्तिः अत्र व्युत्क्रमेणैव भवति। आदौ लम पृथिवी गन्धः, तदनन्तरम् आकाशः, तदनन्तरं यं वायुः, तदनन्तरं वं रन् दीपः, वं नैवेद्यं संसर्वात्मक। वर्ण प्रणवांशभूतो यदि प्रणवस्य अकार उकार मकाराणां कलानां व्याप्तिं व्याप्ति दृष्ट्या यदि एवं ऊह्यते तर्हि तु समीचीनं प्रतीयते। तदा तत्सम्बन्धि वर्णाः लं वम् इत्यादि बीजानि वर्णास्तु कटवशाकारादयः। मूले तेभ्य एव तु इति वर्णानां केशव कीर्त्यादि व्याप्तिः उच्यते दृश्यते। ये तावत्यः इति श्रीकण्ठपूर्णोदर्यादि व्याप्तिः। मातृभिः रुद्रशक्तीनां तथा ग्रथितत्वादुक्तम् एभ्य एव तु इति वर्णौषधिरूपेण व्याप्त्यन्तरम् उत्तिष्ठते। एकैकस्य वर्णस्य एकैका औषधी वर्तते, तो येषां वर्णौषधिरूपेण व्याप्त्यन्तरम् उद्दिश्यते। तो अत्र बहुविधा व्याप्तिः व्यक्तिप्रकारेण साधितम्। यः सर्वत्र यस्मात् प्राप्तचिदग्निभावात् शक्त्यमृतदीधिते जाता वर्णाः तस्मादिति प्रागुक्त एव हेतुः प्रत्येतव्यः। चिदग्निभावात् शक्त्यमृतदीधितेः रश्मिभिः सर्वे वर्णा जाताः इत्येव हेतुः अत्र प्रत्येतव्यः। कलाद्वयं मूर्ति इत्यादीनां वह येषां कलानां और
ब्रह्मादीनां कलादिभ्यः समन्वयगतं भवति इति श्वः द्रक्ष्यामः। ओम नमो अहं पदार्थाय लोकानां स्थिति हेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमात्मा Richardness solamente Santala.